ಶ್ರೀಗೋಮಾತ್ರೇ ನಮಃ. ಆದ್ಯ ದಿವಸಃ ತಿಥಿವಾರನಕ್ಷತ್ರಂ. आङ्ग्लेयसंवत्सरप्रकारेण 2026 संवत्सरः जनवरी मासे 27 दिनाङ्कः मङ्गलवासरः. इदानीं सनातनपञ्चाङ्गप्रकारेण श्रीविश्ववसुनामसंवत्सरे उत्तरायणे शशिरऋतु माघमासे शुक्लपक्षे नवम्यां तिथौ कुजवासरे भरणीनक्षत्रे केसरीपुत्रस्य अनुग्रहप्रसादसिद्धिरस्तु शुभमस्तु तदास्तु. ज्योतिष्यशास्त्रप्रकारेण कुजग्रहस्य दोषनिवारकः हनुमान्. तस्मात् कुजवासरे हनुमन्नामस्मरणमुत्तमम्. तथैव अहम् एतत् श्लोकं पठामि. केसरीपुत्रस्य कपिः कुजदोषनिवारकः वज्रदेहा महावीरः लोकपूजिता वानरः. हनुमान् मारुतिः केसरीदेवस्य पुत्रः अस्ति. सः कुजदोषनिवारयति. सः कपीनां श्रेष्ठः अस्ति. सः महावीरः बलबुद्धिसम्पन्नः. सः कपिवानरः सर्वलोकेषु पूजितः अस्ति. शुभम्.